जय माँ भारती। समाचार अखिल ब्रह्मांड की भूत भविष्य वर्तमान की एमपीएमएस समाचार चैनल अस्ति। अत्र भवतां सर्वेषां हार्दिकं स्वागतम्। सम्प्रति वार्ताः श्रूयन्तां प्राचीकाः वैष्णवी। अन्तर्राष्ट्रीय जगतः मलेशिया दक्षिण पूर्वेशियायां स्थित एक उष्णकटिबन्धीय देशः अस्ति। अयं दक्षिणसागरतः द्विभागयोः विभाजितो स्तः। मलय प्रायद्वीपे स्थितः मुख्य भूमौ स्थितः मलाक्का जलसमुद्रमध्ये पूर्वतटे च दक्षिण चीन सागर अस्ति। देशस्य द्वितीय भागौ यं कदापि पूर्व मलेशिया नामतः अपि ज्ञायते। दक्षिण चीन सागरे ब्रायनिया द्वीपस्य उत्तरीभागे स्थितः अस्ति। मलय प्रायद्वीपे स्थित कुआलालम्पुर देशस्य राजधानी अस्ति। देश दुनिया लद्दाखे चीन देशस्य कोऽपि चपलकार्यं पूर्णं न भविष्यति। बृहत् कालपर्यन्तं युद्धाय तत्पराः सन्ति भारतीय सैनिकाः। शिक्षा प्रथमस्य आवृत्ति सम्पुटं नामाङ्कनस्य इमं तिथौ उद्घाट्यते नामाङ्कन पेट्रोल। संस्कारः लघु व्यापारिणां कृते फेसबुक अकरोत् 32 कोटि रूप्यकाणि सहकारस्य घोषणा। पर्यावरणः कोची भौगोलिक स्थिति भारतस्य दक्षिणी भागे पश्चिमे तटे स्थितः अस्ति। अस्य क्षेत्रफलः 94.8 किलोमीटर अस्ति। नगरस्य प्रसिद्धः बैक वाटर्स् अस्ति। प्रायद्वीपस्य उत्तरे तटे गच्छति। अस्य पश्चिमे लक्षद्वीपे सागर अस्ति। पूर्वशीर्षमुखीय भूमिनागरीय विस्तारः अस्ति। कोच्चि नगरस्य वर्तमान नगरपालिका सीमासु उत्तरपूर्वी मुख्य भूमि च अर्नाकुलम, दुर्गकोच्चि, अर्नापल्ली, कलमेश्वरम, कंकांड्य उपनगरीय क्षेत्र दक्षिण पूर्वे तिरुप्पुनित्रा अस्ति। वेम्नाड सरोवर निकटस्य भूमि अपि अस्ति। आविष्कारः एकीकृत परिपथ इलेक्ट्रॉनिक एक परिपथ सूक्ष्म परिपथ सूक्ष्मजीव केवल सीमस्य नामतः ज्ञायते। अयमेक अर्धचालक पदार्थस्य अन्तिके निर्मितम् इलेक्ट्रॉनिक परिपथः एव भवति, यस्मिन् प्रतिरोध संधारित आदिपेश कॉम्पोनेंटस्य भिन्न डायोड ट्रांजिस्टर आद्य अर्धचालक अवयुत निर्मितः कार्यतम् अस्ति। ऐस्यन्त्रस्य निर्माणनिर्देशं न कृत्वा अर्धचालकस्य अन्तिके सर्वे अवयवानि एकेन सह एक विशिष्ट प्रक्रिया पालनं कुर्वन्तः निर्मितं कार्यतम् अस्ति। महापुरुषः जयनारायण व्यासपुष्करणः भवतः जन्म 1789 अभवत्। असौ भारतीय राजनेता राजस्थानस्य मुख्यमंत्री आसीत्। जोधपुर स्थित जयनारायण व्यवसाय विश्वविद्यालय भवतः नाम्नि स्थित्यते सामाजिक राजनैतिक कर्मे आदि। असौ जीवनगाथाया युगस्य सम्पत् भवतः आत्मयोग निर्मितं नृत्वा भवतः कवितासु भवतः गायनेषु उपन्यासेषु नाट्येषु कथासु च मुखरः अभवत्। व्यासैकः सत्य अर्थे सामाजिक पूर्ण जागरण राष्ट्रीय भावनाया कवि च आसीत्। त्योहारः दमन दिवसस्य च मुख्य त्योहारः दमन देवे सर्वधर्माणां जनत्योहारः अपि अति हर्षोल्लास संपूर्ण मान्यते। मुख्य रूपेण होली, दीपावली, दशहरा, रक्षाबंधन, क्रिसमस, ईद आदि त्योहारः मान्यते। कृष्णगतः पित्त मुग्दल मुक्तावर्णस्य विभाजितकार्थः मुग्दलं पित्त मुग्दलं कथ्यते। यं पित्तवर्णस्य पक्वे स्थूलः भवति। अयं पाषाणे अपि च स्थूलः भवति। मुग्दलम् आवरणम् आवृत्य पक्वा चूर्णं कृत्वा सुस्पिष्टम् अपि निर्मितं कर्तुं शक्यते। भारतीयस्य प्रयोगः मुख्यरूपेण विभिन्न प्रकारस्य द्विदलं खिचड़ी प्रकारेषु च निर्मितं क्रियते। फलं कृष्णदाक्ष ब्लैक करंट कैशमिशस्य रूपे अपि ज्ञायते। परिवारे कौवर्ण्य गुल्मवत् अलता अस्ति यत् तस्य फलस्य कृते उत्पन्नं क्रियते। अयं मध्य उत्तरी यूरोपे उत्तरी एशियाया च समशीतोष्ण भागेषु मूलः अस्ति। अत्र एकः
हृद्यां तहरत् ददाति व्यापकरूपेण व्यावसायिक गृहस्य द्वयोरूपौ कृषिक्रियते। पुष्पं सूर्यमुखी सूरजमुखी वा अमेरिकादेशज वास्तवपादपः अस्ति। अयम् अनेकदेशस्य वाटिकासु उत्पन्नः भवन्ति। अयं कम्पोर्शिटी कुलस्य हेलियन्थक् मूलस्य एकः सदस्यः अस्ति। अस्य गुणे अनुमानतः षष्टिजात्या प्राप्यते, यस्मिन् थालियन्थस् अल्मोस् हेलजन्थस् डिपालमोल्स् हेलियन्थस् मल्टीफॉर्मस् प्राप्यन्ते। योगः क्रियायोगस्य साधना कार्यजनेन पुरातनयोगपद्धत्या रूपे वर्णिता क्रियते, यस्य आधुनिककाले बाबाजी महाभागस्य शिष्य लाहिरी महाशयेन 1861 वित्तीयक्षेत्रे पुनर्जीवित कार्यमस्ति। परमहंस योगानन्दस्य पुस्तकम् ऑटोबायोग्राफी ऑफ योगी महाभागस्य माध्यमेन जनसामान्य प्रसारितः भवत्, यस्मिन् पद्धत्यां प्राणायामस्य कतिपयाः स्तराः भवन्ति, ये ईदृश तकनीकीषु आधारिताः भवन्ति, यस्य उद्देश्यः आध्यात्मिक विकासस्य प्रक्रिया तीव्रं कार्यम् ईश्वरस्य युक्तस्य परं स्थितम् उत्पन्न कार्यम् अस्ति भवति। ब्रह्माण्डः सिनाई पर्वत यम् अरबी भाषायां तोशिन्नई बजबलमुशा कथ्यते। मिस्रस्य सिनाई प्रायद्वीपे उपसन्त कैथरीनस्य स्थितिः पर्वतस्य नाम अस्ति। बुद्धैवजनम् इमं होरी पर्वतस्य नामतः अपि आह्वयन्ति। सिनाई पर्वतस्य पौराणिक कतिपयवारम् उल्लेखं क्रियते। उदाहरणाय जीर् अध्याये तोशिन्नैरस्य रूपपलायनस्य पुस्तके अस्य उल्लेखः कृतम् अस्ति। गणित समान्तरश्रेण्यां परिमितिभागं परिमिति समान्तर श्रेणी कथ्यते। समान्तर केवलं समान्तर श्रेणी कथ्यते। परिमिति समान्तर श्रेण्या योग समान्तर श्रेणी कथ्यते। आयुर्वेद सोमबल औषधीय लवण पाचन विकारे त्वचारोगे वर्णे खुजली हतरोगे ज्वरेन मानसिक विकारे वेदनायाम् अन्नस्थित्या उपचाराय निर्देशित कार्यम् अस्ति। ग्रामनगरं कलता सागरतः 269 मीटरतया स्थितः अस्ति। अयं शिमलानगरतः 260 किलोमीटरस्य दूर्यां स्थितः अस्ति। रिङ्कागपिहोत् पूर्व अयं किन्नौर जनपदस्य मुख्यालयः आसीत्। अयं जनपद मुख्यालयतः 14 किलोमीटरस्य दूर्यां अस्ति। ऊनविंशतिशताब्द्यां ब्रिटिश शासकस्य जनरल लॉर्ड डलहौसी महाशयस्य यात्रा उपरान्त तस्य प्रसिद्धेः महत्त्वं ददात्। अत्र स्थानीय नारायणनागा देवालयशिल्पम् आदर्श उदाहरणम् अस्ति। कल्पायां बौद्धमठ अस्ति, यस्मिन् यानकारगोम्पा अपि योजितम् अस्ति। अद्यस्य प्रमुखघटनाक्रम मलेशिया स्थापना दिवस, पेप्पे न्यू गिन्यां स्वतंत्रता दिवस, अंतर्राष्ट्रीय ओजो प्रांत संरक्षण दिवस, 1755 युवान पैरोल अर्जेंटीनातः विदा, 1775 पिपरागिनी ऑस्ट्रेलियातः स्वतंत्रता प्राप्तं करोत्। मौसम दिने 44 होरापर्यन्तम् अवृष्टिः भविष्यति। तापक्रम पटना 65 डिग्री सेल्सियस, दिल्ली 20 डिग्री सेल्सियस। विविधता मंगलयान भारतस्य प्रथम मंगल अभियान अस्ति। अयं भारतस्य ग्रहेषु अभियानम् अस्ति। वस्तुतः अयं भारतीय अंतरिक्ष अनुसंधान संगठनस्य एकः महत्त्वाकांक्षी अंतरिक्ष परियोजना अस्ति। अस्य परियोजनायाः अन्तर्गते 5 नवम्बर 2013 2:28 पर्यन्तं मंगलग्रहस्य परिक्रमा गतितस्य कृते प्रक्षेपितं कार्यमासीत्। एकः उपग्रहः आन्ध्रप्रदेशस्य श्रीहरिकोटा स्थित सतीश धवन अंतरिक्ष केन्द्रतः ध्रुवीय उपग्रहं प्रक्षेपयान C-25 सफलतायां पूर्वकं प्रक्षेपितं कार्यम् आसीत्। इति वार्ता वैश्विक विदधातु। स्वस्थं वस प्रसन्नं वस। माँ भारती की जय।